अथ 12 सर्गः। ततः काले बहुतिथे कस्मिंश्चित्सु मनोहरे वसन्ते समनुप्राप्ते राज्ञो यष्टुम् मनोभवत्। ततः प्रणम्य शिरसा तम् विप्रम् देववर्णिनम् यज्ञाय वरयामास सन्तानार्थम् कुलस्य च। तथेति च स राजानमुवाच वसुधाधिपम् सम्भाराः सम्भ्रियन्ताम् ते तुरगश्च विमुच्यताम्। सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम्। ततो ब्रवीन्नृपो वाक्यम् ब्राह्मणान् वेदपारगान् सुमन्त्रावाहय क्षिप्रमृत्विजो ब्रह्मवादिनः। सुयज्ञम् वामदेवम् च जाबालिमथ काश्यपम् पुरोहितम् वसिष्ठम् च ये चान्ये द्विजसत्तमाः। ततः सुमन्त्रस्त्वरितम् गत्वा त्वरितविक्रमः समानयत्सतान् सर्वान् समस्तान् वेदपारगान्। तान् पूजयित्वा धर्मात्मा राजा दशरथस्तदा धर्मार्थसहितम् युक्तम् श्लक्ष्णम् वचनमब्रवीत्। मम तातप्यमानस्य पुत्रार्थम् नास्ति वै सुखम् पुत्रार्थम् हयमेधेन यक्ष्यामीति मतिर्मम। तदहम् यष्टुमिच्छामि हयमेधेन कर्मणा ऋषिपुत्रप्रभावेण कामान् प्राप्स्यामि चाप्यहम्। ततः साध्विति तद्वाक्यम् ब्राह्मणाः प्रत्यपूजयन् वसिष्ठप्रमुखाः सर्वे पार्थिवस्य मुखाच्युतम्। ऋष्यशृङ्गपुरोगाश्च प्रत्योचनृपतिम् तदा सम्भाराः सम्भ्रियन्ताम् ते तुरगश्च विमुच्यताम्। सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम्। सर्वथा प्राप्स्यसे पुत्रांश्चतुरोमितविक्रमान् यस्य ते धार्मिकी बुद्धिरियम् पुत्रार्थमागता। ततः प्रीतो भवद्राजा श्रुत्वा तु द्विजभाषितम् अमात्यानब्रवीद्राजा हर्षेणेदम् शुभाक्षरम्। गुरूणाम् वचनाच्छीघ्रम् सम्भाराः सम्भ्रियन्तु मे समर्थाधिष्ठितश्चाश्वः सोपाध्यायो विमुच्यताम्। सरैवाश्चोत्तरे तीरे यज्ञभूमिर्विधीयताम्। शान्तयश्चाभिवर्धन्ताम् यथा कल्पम् यथाविधि शक्यः कर्तुमयम् यज्ञः सर्वेणापि महीक्षिता। नापराधो भवेत् कष्टो यद्यस्मिन् क्रतुसत्तमे छिद्रम् हि मृगयन्त्येते विद्वांसो ब्रह्मराक्षसाः। विधिहीनस्य यज्ञस्य सद्यः कर्ता विनश्यति तद्यथा विधिपूर्वम् मे क्रतुरेष समाप्यते। तथा विधानम् क्रियताम् समर्थाः करणेष्विह। तथेति च ततः सर्वे मन्त्रिणः प्रत्यपूजयन् पार्थिवेन्द्रस्य तद्वाक्यम् यथा ज्ञप्तमकुर्वत। ततो द्विजास्ते धर्मज्ञमस्तु वन्पार्थिवर्षभम् अनुज्ञातास्ततः सर्वे पुनर्जग्मुर्यथागतम्। गतेषु तेषु विप्रेषु मन्त्रिणस्तान्नराधिपः विसर्जयित्वा स्वम् वेश्म प्रविवेश महामतिः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 12 सर्गः।